क्षसमर्दं रघुपतिं सक्रारि विद्वंसिनं सुग्रीवेप्सिद राज्यतं सुरपते पुत्रान्तगं सार्गिणम् भक्तानां मयप्रदं भयकरं बाबौघ विध्वंसिनम् सेवितपादपद्मयुगलं रामं भजे श्यामलम् गन्धर्वायुधकोडिकोडितुलिदं कालाम्बुदश्यामलम् गम्बुग्रीवमुतरकौस्तुभदरं कर्णावदं सोद्बलं स्मितमुगं चिन्मुत्रया लङ्कृतम् सीता सगिरं सिंहासनस्तं भजे साकेते नवरत्नभङ्क्तिकसिदे चित्रद्वजालङ्कृते वासे स्वर्णमये तलेष्टललिते पद्मे विमानोत्तमे आसीनं परतादिसोदरजने

कल्याणां परवेष्टिदं कमलया युक्तं कलावल्लभं कल्याणासलकार्मुगप्रियसगं कल्याणरामं भजे मुक्तेर्मूलं मुनिवर कृतानन्दगन्तं मुगुंतं, कूढस्थाख्यं सगलवरदं, सर्वैस धन्यरूपम् नातातीतं कमलिनलयं नाता तत्वं। नातातीतं प्रकृतिरहितं रामचन्द्रं बजेकम् ताराकारं निखिलनिलयं तत्त्वमयस्यादिलक्षयम् सप्तवाद्यं त्रिगुणरहितं व्योममङ्गुष्टमाद्रम् निर्वाणाख्यां सगुणमगुण व्योमरन्तरान्तरस्थम् सौक्ष्ं नान्तप्रणवसहितं रामचन्द्रं भजेहम् निजानन्ताकारं निगमदो रघरादितपदं परब्रह्खानन्दं परमपदगं पापकरणम् प्रपाभार भारं परम पुरुषं पद्मनिलयं भजे रामं श्यामं प्रकते करतिं निर्गुणमहं साकेते नगरे समस्तम हिमातारे जगनमोहने त्नस्तम्भ सहस्रमण्डप वसिष्ठ शाम्बुजे सुगव्यासि सुगव्यासिदिभिर्मौनिभिहे देहं लक्ष्मणलोकबालसहितं सीता भजे रामं श्यामाभिरामम् कोडिसूर्यप्रकाशं रणीं सरमुखसरिं सारुगोदण्डस्तम् कालं कालाग्निरुद्रं रिभुकुलदघनं विघ्नविच्छेददक्षम् भीमं भीमाट्टघासम् सगलभयकरं रामचन्द्रं भजीकम् श्रीरामं भुवनिकसुन्दरधनुं धारादर राजीवाय दलोचनं रघुवरं रागेदुबिम्बाननं गोदण्डादिनि जायुताश्रिद भुजैर्प्रान्तं भक्तजनावनं रघुवरं श्रीरामचन्द्रं भजे श्रीवत्साङ्गमुतार कौस्तुभसलसत्प्रीताम्परालङ्कृतं नानारत्नविराजमानमगुडं नीलाम्बुदश्यामळम् कस्तूरि कनसारसर्चिददनंतार मालादरम् गन्धर्वायुधचुन्दरं रघुपदीं सीता समेतं भजे सदानन्द देवे सहस्रारपद्मे कलचन्द्रबियोषधारामृतान्ते स्थितम् राममूर्तिं निषेवे निषेवेन्यतैभवं नः सेवेन सेवेन सेवे सुतभासि तद्वेवमध्ये विमाने सुबर्वाणि वृजोज्ज्वले शेषतल्पे निषण्णं रमाङ्गं निषेवे निषेवेन्त्यैवदं न ेवेन सेवेन सेवे सिदं सं समानन्दमानन्दगन्धं सूक्ष्मं नाक्यरन्तारान्त्राले सघहं सं ससचक्रं ससङ्गं सभिताम्बराङ्गम् परजान्यदैवं न जाने न जाने चतुर्वेदकोडोलसत्कारणाज्ञं स्फुरतिव्यये मानिके भोगिदल्पे परं दाममूर्तिं निषण्णं निषेवे निषेवेन्य दैवं न सेवेन सेवे, सेवे। सिंहासनस्तं सुरसेवे रत्नाकितालङ्कृतपादपद्मं सीतासमेतं सति सूर्यनेत्रं रामं भजे राघव रामचन्द्रम् रामं पुराणपुरुषं रमणीयभेषं राजादिराजमुकुटार्चितपादबीडम् सीतापदीं सुनयनं जगदीर्घवीरं श्रीरामचन्द्रमणिसं कलयामि चेदे परानन्दवस्तुस्वरूपादिसाक्षीं परब्रह्मगङ्ग्यं परं ज्योतिमूर्तिं पराशक्तिमित्रा प्रिया रातिताङ्क्रीम् परं दामरूपं भजे रामचन्द्रम् मन्तस्मितं कुण्डलखण्डभागं पीताम्बरं भूषिणभूषिदाङ्गं नीलोत्बलाङ्गं भुवनैकमेत्रम् रामं भजे राघवरामचन्द्रम् अचिन्त्यमव्यक्तमनन्तरूप मैदमानन्तमनादिगं गम् पुण्यस्वरूपं पुरुषोत्तमाज्ञं रामं भजे राघव रामचन्द्रम् पद्मासनस्थं सुरसेविधव्यम् पद्मालयानन्त कडाक्ष जे राघव रामचन्द्रम् अनन्तकीर्तिं भरदं प्रसन्नम् पद्माचनं सेवकपारिजातं राचादिराजं रघुवीरकेतुं रामं भजे राघव रामचन्द्रम् सुग्रीवमित्रम् सुजनानुरूपम् लङ्कागरम् राक्षवंशनासं वेदाश्रयाङ्कं विपुलाय दाक्षम् रामम् भजे राघव रामचन्द्रम् सकृत्प्रणतरक्षायां साक्षि यस्य विभीषण सापराद प्रतीकार स श्रीरामो गतिर्ममा बलमूलासिनौ तान्तौ ताबसौ धर्मचारिणौ रक्षकुलविगन्तारौ प्रादौ रामलक्ष्मणौ तरुणौ रूपसम्पन्नौ सुकुमारौ मकाबलौ पुण्डरेकविशालाक्षो से रक्षुणाचिनाबरो कौसल्याणयनीन्तुं दशरथमुकारमार्धाण्डं सीतामनस हंसं रामं राजीवलोचनं वन्दे पर्जनम् बाबीजनम भार्जनम सुगसंपदम दर्जनम क्या मधुतानम राम रामेते केतनम न जाने जाने जाने, जाने रामत्वन्ना मवाई बवम सर्वेशो बागवान संपूर्ण वेतिवा नवा करदलत्रुदसावं कालमेघस्वरूपम् सरसि जदलनेत्रं सारुघासं सुगात्रम् विचनुधवनभासं विक्रमोदक्रवेशं प्रणमत रघुनाथं जानके प्राणनादम्